कुटुंबानां क्षेमस्थैर्यवीर्यजयाय आरोग्यैश्वर्याय विजय वेंकटेश्वर स्वामी देवता संपूर्ण वेंकटेश्वर स्वामी देवताभ्यो नमः। ओम वेंकटेशाय नमः। ओम चंद्रप्रकाशाय नमः। शास्त्रवासाय नमः। मायाविमानाय नमः। ओम गणपतिवासने नमः। मनस्पते मनसाक्षाय नमः। कृष्णाय नमः। दामोदराय नमः। नीलमेघवाय नमः। ब्रह्मादिकुमाराय नमः। अगत्यात् गोत्राय मुनियार्थिकाय नमः। सर्वैश्च पूर्वैराचार्ये सत्कृतायास्तु मङ्गलम्। ॐ तद्विष्णो परं पदं सदा पश्यन्ति सूर्यः दिवेव चक्षुरादितं तद्विप्रासोऽन्यो जाग्वान् संविन्दते विष्णोर्परमं पदं पर्याप्यान्तराय उत्तमः भवति सर्वस्याप्ते सर्वसिद्धे सर्वयोजनाः श्नोति सर्वं जयते। ఏడుకొండలవాడ వెంకటరమణ గోవింద ఆపదముక్కులవాడ అనాథ రక్షక గోవింద గోవింద సర్వదేశ దశాకాలే సవ్యాయ పరాక్రమ శ్రీరామానుజార దివ్యాజ్ఞా వర్ధతా ఉద్వర్తాం శ్రీరామానుజార దివ్యాజ్ఞా ప్రతిభాసముజ్వల దిగంత వ్యాపిని భూయాత్ సాహి లోకదేశిని శ్రీమన్న శ్రీరామ वृषभाधीश्वर एव दैवतं नः फणिशैलाधिपदेव दैवतं नः भगवान् श्री वेङ्कटेव दैवतं नः श्री श्रीनिवास परदैवतं नः श्री श्रीनिवास परमादकं नः श्री श्रीनिवास कुलदैवतं नः श्री श्रीनिवास परमागतिं नः वक्त्राब्धे भाग्यलक्ष्मी करतलकमले सर्वदा सर्वलक्ष्मी द्वारदण्डे वीरलक्ष्मी हृदयसरस्ये भूतकारुण्यलक्ष्मी खड्गाग्रे शौर्यलक्ष्मी निखिलनगराडम्बरे कीर्तिलक्ष्मी सर्वाङ्गे सौम्यलक्ष्मी मयतुविजयतां सर्वसाम्राज्यलक्ष्मी श्रीर्वर्चस्य मायुष्य मारोग्यानादीनां शोभामानं मदीयते
धान्यं धनं वशं बहुसंप्रदां सुजितसंपत्तिं दीर्घामायुः शतमानं भवति शतायुः पुरुषशतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। अस्य एकादश पर्वतन संदर्भेण श्री वेंकटेश्वर स्वामी देवालय प्रतिष्ठापना सर्वे देवता परिपूर्णानुग्रह प्रसाद सिद्धि द्वारा निरंतरं भगवत सेवानुकूलता सिद्धिरस्तु। कल्याण निधये निधयेत्यां श्री वेंकट निवासाय श्रीनिवासाय अनुग्रह सिद्धिर्भवतु। रोचनो रोचमान शोभन शोभमान कल्याणमान धान्यं पशुपुत्रदानं दीर्घमायुः। अव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतां लयम् नो मृत्युश्च तदामृतं च समभो नान्नो नरके स्थितिः तत्रैकस्त्वमशिष्यता किल प्रकाशात्मना कालकर्म गुणाश्च जीवनिवः विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययो तेषां नैव वदन्त्य सत्त्वमयि भो त्यक्त्वात्मना तिष्ठताम् नो चेत् किं गगनप्रसूरसदृशां भूयो भवैः सम्भवः एवं च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि चक्षुभे त्रिभुवने भवाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधोस्तस्याः सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बितो विविक्त्वान् जीवोऽपि नैवारः कालादिप्रतिबोधिता च भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सर्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमेतुर्बोधनिष्पादकः चक्रेऽस्मिन् स विभुल्पबोधकमहं तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमा त्रिविधता आसाद्य वैकारिको भूयस्तैजसतामसाविति भवन्नागेन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा आतार्कपाश्यश्विनो वनीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यममिदं तच्चान्तःकरणं विभो तव बलात् सत्त्वं स एवासृजन्
जातस्तैजसतो दशेन्द्रियगणस्तत्रामसांसात् पुनः तन्मात्रं नभसो मरुत्परपते शब्दे जनि त्वन्बलान् शब्दाभ्यो मततस्सज्जितविभो स्पर्शं ततो मारुतम् तस्माद्रूपमतो महोदचसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवान् प्रकाशयस्तामसात् एते भूतगणास्तजेन्द्रियगणा देवाश्च जाता पृथक् नो शेकुर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा त्वं नानाविधसूक्तिभिर्नुतगुण तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डं यदा अंडं तत्खलु पूर्वसृष्टिसलिले तिष्ठन् सहस्रं समा निर्विन्दन्न कृता चतुर्दशगजध्रुवं विराडाद्वयम् सहस्रैकरपादमूर्धनिवहैर्निःशेषजीवात्मको निर्भातोऽसि मरुत्पराधिपसमां त्रायस्व सर्वामयात् नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मी नारायण नारायण गोविन्द విరాట్ పురుషుడి జగదాత్మతత్వము 6వ దశకం అన్నమాట. ఏవం చతుర్దశ జగన్మయతాం గతస్య పాతాళమీశ తవ పాదతలం వదంతి పాదోద్వదేశమపి దేవరసాతలం తే గుల్భద్వయం ఖలు మహాతలమద్భుతాత్మన్ జంఘే తలాతలమదో సుతలం చ జానో किञ्चोरुभागयुगलं वितलातले द्वे शोणीतलं जगनमम्बरमङ्गनाभिः वक्षश्च चक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरपि अन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्दा छन्दांसि केशवघनास्तव केशपास्याः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहम् लक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशो स्वीययुगलं तव न्यासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्टौ तारागणाश्च रजनाश्च मनश्च दंष्टा माया विलासहसितं शशितं समीरो जिह्वाजलं वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवाः पृष्ठं धर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्षा क्षुक्षिसमुद्रमिव वसनं तु सञ्जे सेफः प्रजापतिरसौ वृषणौ च मित्रः
श्रोणीस्थलं मृगगणा पदयोर्नखास्ते अस्त्युष्कसैन्धवमुखागमनं कालः विप्रादिवर्णभवनं वदनाब्जबाहु चारोरुयुग्मचरणं करुणाम्बुजे संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैला नाड्यसरिसमुदयस्तरवश्चरोमा जीयादिदं वपुरनिर्वचनीयमीसा ईदृग्जगन्मय वपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्दिरोगान् नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द లక్ష్మీనారాయణ నారాయణ గోవింద. 7వ దశకము హిరణ్య గర్భుడి ఉత్పత్తి, బ్రహ్మగారి ఉత్పత్తి అన్నమాట ఇది. ఏవం దేవ చతుర్గ్రసాత్మక జగద్రూపేణ జాత పునః తస్యోర్ధ్వం ఖలు సత్యలోకనిలయే జాతోసి ధాతా స్వయం యం సంసంతై హిరణ్యగర్భమఖిల త్రైలోక్య జీవాత్మకం यो भूस्फीतरजो विकार विकसन्नासासि वृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्विवान् तावत्त्वं जगतां पते तव तपे एवं हि वैहायसि वाणी मे नमसि श्रवश्रुतिसुखां कुर्वन् तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जला पूर्णे जगन्मण्डले दिक्षु द्वीक्षकिपत्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसस्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नोऽपि कुरुते भाते जगद्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गता सान्द्रानन्दजरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमणि श्यामावदातद्विषो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथाविधोन्नतपदा दीप्यन्ति दिव्या जनाः तत्ते धामनिरस्त सर्वशमलं वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विजुल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विज्योतिता सान्तरा त्वत्पादाम्बुजसौधवैककुतुकात् लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवं तते पदं देहि मे तत्रैवं प्रतिदर्श्यते निजपदे रत्नासनाध्यासितम् भास्वत्कोटिलसत्किरीटकटका व्याकल्पदी प्राकृति
సాంకితమాప్తక. మన ఛానల్లో ప్రసారమవుతున్న అన్ని భక్తి కార్యక్రమాలు మరియు ఇతర కార్యక్రమాల లింకు మీ మొబైల్కి రావాలి అనుకుంటే డిస్క్రిప్షన్లో ఉన్న మా వాట్సాప్ గ్రూప్లో జాయిన్ అవ్వండి. అన్ని భక్తి కార్యక్రమాలు మిస్ కాకుండా వీక్షించండి. ఆ భగవంతుని కృపకు కరుణకు పాత్రులవ్వండి. మా కార్యక్రమాలను వాట్సాప్ గ్రూప్లోను, టెలిగ్రామ్ గ్రూప్లోను మరియు ఫేస్బుక్ పేజ్లోను కూడా వీక్షించవచ్చు.